नमः सर्वेभ्यः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ह्यस्तनवर्गे अस्माभिः कृत्प्रत्ययानां कृदन्तशब्दानां विषये च पीठिका दृष्टा। चतुर्णां कृत्प्रत्ययानां विषये विस्तारेण अध्ययनमपि कृतम्। तस्य झटिति पुनरावर्तनं कृत्वा अद्य अग्रे गच्छामः। आरम्भे वयं किं दृष्टवन्तः? पदानां प्रकारद्वयमस्ति, प्रकृतेः अपि प्रकारद्वयमस्ति, प्रत्ययानां तु सप्तभेदाः सन्ति। एतेषां सप्तभेदानां परस्परसम्बन्धाः अपि अस्माभिः विस्तारेण दृष्टाः। ये प्रत्ययाः धातुभ्यः आगच्छन्ति, येषां योजनेन प्रातिपदिकस्य निर्माणं भवति, ते कृत् प्रत्ययाः इति अपि तस्य व्याख्या अस्माभिः दृष्टा। आनन्दमहोदयेन पृष्टं कृत् इति किमर्थं नाम दत्तं, तस्य विषये मया अद्यापि अन्वेषणं कृतं, परन्तु तस्य किमपि उत्तरं मया इदानीमपि न प्राप्तमस्ति। यदि अहं प्राप्स्यामि तर्हि अनन्तरं वदिष्यामि। तदनन्तरम् आहत्य 150 कृत्प्रत्ययाः सन्ति। एतदपि अस्माभिः दृष्टं। 50-शतोत्तरशतं कृत्प्रत्ययाः। एते सर्वे कृत्प्रत्ययाः सर्वेभ्यः धातुभ्यः न विधीयन्ते, तस्य विषये केचन नियमाः सन्ति। तदनन्तरं कृत्प्रत्ययेषु अनुबन्धाः के सन्ति, कथम् अनुबन्धानां निश्चयः कथं करणीयः, तदपि अस्माभिः दृष्टम्। एतेषाम् अनुबन्धानां लोपः भवति इति अस्माभिः दृष्टम्। कानिचन उदाहरणानि दृष्टानि। अनुबन्धलोपात् अनन्तरं यु इत्यस्य अन आदेशः भवति, वु इत्यस्य अक आदेशः भवति, तथा वि इत्यस्य लोपः भवति इति अपि अस्माभिः दृष्टम्। तदनन्तरं कृत्प्रत्ययानां प्रयोगसमये केषुचन स्थलेषु गणविकरणम् आगच्छति, तस्य विषये ज्ञानं प्राप्तं। यत्र षकारः अनुबन्धः अस्ति तत्र गणविकरणम् आगच्छति, अन्यत्र गणविकरणं न आगच्छति। तत्र स्लैड् मध्ये एकः दोषः आसीत्, नृत प्लस् क्त इत्यत्र मया केवलं नृत इति लिखितमासीत्, तत्र डबल् त अस्ति, नृत इति लिखितमस्ति। हरिणी महोदय pointed it out, so thank you for that. तदनन्तरं कृत्प्रत्ययानां विषये इडागमः इति यत्किमपि अस्ति, तस्य विषये विस्तारेण अस्माभिः चर्चा कृता। अत्रापि मया एकः दोषः कृतः आसीत्। तत्र प्रथमायां पङ्क्तौ अपि क्वसु इति लिखितमासीत्, द्वितीयायां पङ्क्तौ अपि क्वसु इति लिखितमासीत्। तत्र अहम् उक्तवान् क्वसु इति केवलं प्रथमायां पङ्क्तौ एव भवेत्, द्वितीयायां पङ्क्तौ न भवेत्। तत्तु दोषपूर्णं। क्वसु केवलं द्वितीयायां पङ्क्तौ भवेत्, प्रथमायां पङ्क्तौ न भवेत्, यथा क्वसु इत्यपि वेदेषु दृश्यते। So let me repeat what I said yesterday. If you remember on this slide, the kwasu pratyay was there on both the lines, and I told that it was a mistake, and kwasu should be only on the first line and not on the second line. Actually, the kwasu pratyay is only seen in the Vedas, not in the lokas. So kwasu also comes on the second line. The case where प्रत्ययाः केवलं वेदेषु दृश्यन्ते, तत्र एव क्वसु प्रत्ययस्य समावेशः भवति। अतः लोकेषु केवलम् 8 प्रत्ययाः एव प्रयुज्यन्ते, क्त, क्तवतु, क्त्वा, तुमुन्, तव्य, तव्य, तृच्, तृन्। So this was one small mistake that I wanted to rectify. अतः कृत्प्रत्ययानां प्रकारद्वयं सेट् अनिट्, धातूनां प्रकारत्रयं सेट् अनिट् तथा वेट्। तत्र यदि धातुः सेट् अस्ति, प्रत्ययः अपि सेट् अस्ति, तदा एव इडागमः भवति, अन्यत्र इडागमः न भवति। अस्य विषये अस्माभिः दृष्टं, तस्य कोष्टकम् अपि दृष्टम्। कृदन्तानां 4 प्रयोजनानि अस्माभिः अधीतानि: नाम, विशेषणम्, अव्ययं तथा क्रिया। तदनन्तरं णवुल्, तृच्, तव्यत् तथा अनीयर् एतेषां प्रत्ययानां विषये विस्तारेण अध्ययनं कृतम्। क्रियायाः कर्ता अस्मिन् अर्थे ण्वुल् तथा तृच् उभावपि प्रत्ययौ विधीयते। ण्वुल् प्रत्ययस्य रूपं कर्तुं णिजन्तं कृत्वा यति नो चेत् यते इत्यस्य स्थाने क इति स्थापयामश्चेत् तस्य रूपं सिद्ध्यति। कानिचन उदाहरणानि अपि दृष्टानि। तृच् प्रत्ययस्य विषये अयं सेट् प्रत्ययः अस्ति इति स्मर्तव्यम्। अतः सेट् धातुषु इडागमः भवति, अन्यत्र इडागमः न भवति। तत्रापि एकः सामान्य नियमः दृष्टः, धातोः तुमुन् प्रत्ययान्तरूपं कृत्वा इत्यस्य स्थाने ऋ इति स्थापयामश्चेत् रूपसिद्धिर्भवति। So please remember once again, all these are just the tricks
actual prakriya is going to be complex, and because this is just an overview class, I'm not going to give you the actual prakriya. I'm just going to give you a simpler way to quickly find out the meaning, so that you find out the form, so that you can start using it in your sentences. प्रयोग समये रूप सिद्धि रूप निर्माणं झटिति कथं करणीयं तदर्थम् एते सर्वे नियमाः मया अत्र पाठिताः सन्ति। तृच् प्रत्ययानामपि उदाहरणानि पाठितानि। तदनन्तरं तव्यत् तथा अनियत् प्रत्ययोः विषये अस्माभिः दृष्टं यत् विधिं दर्शयितुं सर्वेभ्यः धातुभ्यः एतौ प्रत्ययौ भवतः केवलं कर्मणि तथा भावे प्रयोगे एव एतेषां प्रयोगः भवति। अतः रामः पाठं पठतु इत्यत्र रामेण पाठः पठ्यताम् इति कर्मणि प्रयोगं कृत्वा तदनन्तरं रामेण पाठः पठितव्यः नो चेत् पठनीयः इति रूपसिद्धिः इति वाक्यं भवति। तव्यत् प्रत्ययस्य रूपसिद्धेः नियमः तुमुन् प्रत्ययान्त रूपं कृत्वा उम् इत्यस्य स्थाने अव्य इति स्थापनीयं। तथा अनियर् इत्यस्य रूपसिद्धिं प्राप्तुं गुणादेशं कृत्वा अनीय इति योजनीयम् इति अस्माभिः विस्तारेण दृष्टं। तस्य उदाहरणानि अपि दृष्टानि। अतः चत्वारः प्रत्ययाः ण्वुल् तृच् तव्यत् तथा अनियर् एते चत्वारः प्रत्ययाः अस्माभिः विस्तारेण दृष्टाः। अद्य अन्ये प्रायः 10-15 सन्ति, तेषां विषये विस्तारेण अध्ययनं कुर्मः। So there is one point that again I want to tell today, that for all the pratyayas that are going to follow, I am not going to tell the detailed prakriya. प्रक्रियायाः सम्पूर्णरूपेण अध्ययनम् अत्र न भविष्यति। केवलं ट्रिक्स् नो चेत् सामान्य नियमं यत्र यत्र सामान्य नियमाः लघु नियमाः सन्ति तत्र तत्र अहं वदिष्यामि। यत्र यत्र न सन्ति तत्र तत्र केवलं पुस्तके रूपं दृष्ट्वा रूपं स्मरन्तु इति एव वदिष्यामि। यदि जनाः इच्छन्ति तर्हि अन्यस्मिन् कस्मिंश्चित् वर्गे एकं प्रत्ययद्वयं वा स्वीकृत्य तेषां प्रक्रियायाः विषये विस्तारेण चर्चां कुर्मः। So even if you take just one pratyay, say kt, ktavatu, tva, whatever, the prakriya is pretty detailed. It has like lot of rules. So just one or two classes are probably required for just one pratyaya to understand it thoroughly. अतः अद्य तु तस्य विषये चर्चा न भविष्यति। इच्छन्ति चेत् अग्रे गत्वा क्त इति प्रत्ययं स्वीकृत्य तस्य विषये ये केऽपि 10, 15, 20 नियमाः सन्ति तेषां विषये यथाशक्तम् अध्ययनं करिष्यामः। So these 4 pratyayas that we saw yesterday are pretty easy. अग्रे गत्वा किञ्चित् काठिन्यं वर्धते, तस्य विषये क्रमेण पश्यामः। So the next pratyaya that we are going to see today is ktva तथा ल्यप्। एतयोः प्रत्ययोः विषये विस्तारेण पश्यामः। प्रायः वयम् एतेषां प्रयोगं बहुवारं कुर्मः। अहं गत्वा पठामि, नो चेत् सः प्रपठ्य शेते इति किमपि वयम् एतेषां प्रयोगः प्रायः पुनः पुनः कर्तुं शक्नुमः। तस्य विषये के नियमाः सन्ति तस्य इदानीं ज्ञानं प्राप्नुमः। यत्र द्वयोः क्रिययोः कर्ता समानः अस्ति तत्र या क्रिया प्रथमं भवति तां दर्शयितुम् अनुपसर्गेभ्यः धातुभ्यः क्त्वा प्रत्ययः भवति, उपसर्गेभ्यः धातुभ्यः ल्यप् प्रत्ययः भवति। उदाहरणं पश्यामश्चेत् स्पष्टं भवेत्। रामः वनं गच्छति, अनन्तरं रामः जलं पिबति। अत्र क्रियाद्वयमस्ति, द्वे क्रिये स्तः। प्रथमं तु गमनक्रिया, द्वितीया अस्ति पानक्रिया। रामः वनं गच्छति इति प्रथमं वाक्यं, रामः जलं पिबति इति अपरं वाक्यं। प्रथमा क्रिया प्रथमं भवति, द्वितीया क्रिया अनन्तरं भवति। तत्र प्रथमां क्रियां दर्शयितुं त्वा प्रत्ययस्य प्रयोगः भवति। रामः वनं गत्वा जलं पिबति। कृष्णः प्रणमति, अनन्तरं कृष्णः उपविशति। कृष्णः प्रणम्य उपविशति। अत्र प्र प्लस नम इति उपसर्गः अस्ति, अतः ल्यप् प्रत्ययस्य प्रयोगं कृत्वा रूपसिद्धि भवति। अत्र एकः विशेषः ज्ञातव्यः। यत्र द्वयोः क्रिययोः कर्तारौ समानौ न स्तः तत्र क्त्वा प्रत्ययस्य नो चेत् ल्यप् प्रत्ययस्य प्रयोगः न भवति। So remember that for ktva and lyap
you must have the karta of both the actions to be one and the same. यत्र कर्तारौ भिन्नौ स्तः तत्र एतयोः प्रयोगः न भवति. उदाहरणं पश्यामः. रामः गच्छति अनन्तरम् अहं गच्छामि. तत्र प्रथमापि गमनक्रिया द्वितीयापि गमनक्रिया. प्रथमा क्रिया प्रथमं भवति अनन्तरं द्वितीया क्रिया भवति, परन्तु द्वयोः क्रिययोः कर्तारौ समानौ न स्तः. रामः गच्छति इत्यत्र तु रामः कर्ता अस्ति, अहं गच्छामि इत्यत्र तु अहं कर्ता अस्मि. अतः अत्र मिलित्वा रामः गत्वा अहं गच्छामि इति सम्यक् नास्ति. प्रायः अत्र सतिसप्तमेः प्रयोगं कृत्वा वाक्यं भवति रामे गतवती सति अहं गच्छामि इति वक्तुं शक्यते, परन्तु रामः गत्वा अहं गच्छामि इति अत्र सम्यक् नास्ति, सुष्ठु नास्ति, यतः द्वयोः क्रिययोः कर्तारौ समानौ न स्तः. So this is very important point to remember, that you should have the doer of both the kriyas to be same, otherwise you can apply ktva and lyap pratyaya. त्वा प्रत्यय इट्, ल्यप् प्रत्यय अनिट् अस्ति. इट् प्रत्ययानां या आवली अस्माभिः दृष्टा तत्र त्वा आसीत्, अतः त्वा प्रत्ययः इट् अस्ति, ल्यप् प्रत्ययः अनिट् अस्ति. यथा पठ, पठित्वा, प्रपठ्य इति रूपाणि भवन्ति. क्त्वा प्रत्ययान्तशब्दाः ल्यप् प्रत्ययान्तशब्दाः च अव्ययानि सन्ति. एतेषां विषये अपि अस्माभिः पूर्वं दृष्टं. यानि चत्वारि प्रयोजनानि आसन् तत्र अव्ययम् इति एकं प्रयोजनम् आसीत्. तत्र त्वा प्रत्ययस्य नो चेत् ल्यप् प्रत्ययस्य प्रयोगं कृत्वा अव्ययनिर्माणं कर्तुं शक्यते. अव्यय इत्युक्ते किं? यस्य व्ययः न भवति, इत्युक्ते यस्य लिङ्गपरिवर्तनं न भवति, वचनपरिवर्तनं न भवति, विभक्तिपरिवर्तनं न भवति, तदव्ययम्. रामः अपि पठित्वा एव गच्छति, बालिके अपि पठित्वा एव गच्छतः, वयं prapatya eva gacchamaha. So the word prapatya will remain as it is, or the word pathitva will remain as it is, irrespective of karta, karma, kriya pad, whatever. Atah tasya nama avyaya iti asti. Tva pratyasya lyap pratyasya च प्रक्रिया किंचित क्लिष्टा अस्ति. अतः तस्य विषये इदानीम् अद्य चर्चां न कुर्मः. कृदन्त रूपनन्दिनी नो चेत् कृदन्त रूपमालां दृष्ट्वा त्वा प्रत्ययस्य ल्यप् प्रत्ययस्य च रूपाणि कानि सन्ति तानि कृपया तस्य अध्ययनं भवितुं शक्यते, तस्य स्मरणमपि पठनमपि भवितुं शक्यते. So twa and lyap are pretty common pratyayas. More and more you use them or get used to them, you will be easily able to remember these forms. Of course there are rules of how to create them, but they are pretty complex, so we are not going to talk about them in this class. Maybe we can take a separate class just for the twa pratyay. There are like some 15-20 rules. We'll talk about them in details if people are interested. So that's all about twa तथा ल्यप. अग्रे तुमुन् प्रत्ययस्य विषये वदामि. तत्पूर्वं त्वा तथा ल्यप प्रत्ययस्य विषये प्रश्नाः सन्ति चेत् पृच्छन्तु. एको प्रश्नः. वदतु. अत्र ल्यप् इत्यत्र उपसर्गः अस्ति चेत् ल्यप् इति, उपसर्गवत् अन्यरीत्यापि तत्र ल्यप् इति वदामः. उदाहरणं नमस्कृत्य इति वदामः किल. नमस्कृत्य इति वदामः. तत्र उपसर्ग इति सामान्यरूपेण तु उच्यते. प्रायः तु तत्र कोऽपि समासः अस्ति चेत् ल्यप् प्रत्ययस्य प्रयोगः भवति इति सूत्रे लिखितमस्ति. यत्र यत्र धातुना सह समासः भवति तत्र तत्र ल्यप् प्रत्ययस्य प्रयोगः भवति, परन्तु सामान्यरूपेण तु उपसर्गः एव तत्र आगच्छति इति पुस्तकेषु लिखितमस्ति. तत्रापि ल्यप् इत्येव. यत्र यत्र समासः भवति तत्र तत्र ल्यप् प्रत्ययस्य एव प्रयोगः करणीयः. अस्तु. स्पष्टीकृत्य, नमस्कृत्य, पुरस्कृत्य एतत् सर्वम्. अस्तु, तर्हि अग्रे गच्छामः. तुमुन् प्रत्ययस्य विषये चर्चां कुर्मः. यत्र एका क्रिया भविष्यत् काले भविष्यति तदर्थं च द्वितीया क्रिया भवति. सो आई विल एक्सप्लेन दिस, लेट्स रीड इट. यत्र एका क्रिया भविष्यत् काले भविष्यति तदर्थं द्वितीया क्रिया भवति, तत्र भविष्यत् कालवाचिनीं क्रियां दर्शयितुं तुमुन् प्रत्ययस्य प्रयोगः भवति. उदाहरणं पश्यामः. रामः पठिष्यति तदर्थं रामः शालां गच्छति.
अतः प्रथमा क्रिया पठन क्रिया तु भविष्यत् काले भवति तदर्थं द्वितीया क्रिया भवति so there is going to be one action that happens in the future and a second action happens so that the first action can happen in the future so प्रथमा क्रिया भविष्यत् काले भविष्यति तदर्थं द्वितीया क्रिया भवति तत्र भविष्यत् कालवाचिनीं क्रियां दर्शयितुं तुमुन् प्रत्ययस्य प्रयोगः भवति रामः पठिष्यति तदर्थं रामः शालां गच्छति रामः पठितुं शालां गच्छति so the point to remember here is that तुमुन् प्रत्ययस्य प्रयोगे प्रथमा क्रिया सदा भविष्यत् काले एव भवति रामः अपठत् तदर्थं रामः शालाम् अगच्छत् रामः पठितुं शालाम् अगच्छति इति प्रायः न भवति किमर्थं तत्र विभाजनं कुर्मश्चेत् प्रथमा क्रिया भविष्यत् काले एव स्थापनीया इति सूत्रे लिखितमस्ति अतः प्रथमा क्रिया भविष्यत् काले एव भवति द्वितीया क्रिया तु कस्मिन्नपि काले भवितुमर्हति कृष्णः कंसं हनिष्यति तदर्थं कृष्णः मथुरां गतवान् कृष्णः कंसं हन्तुं मथुरां गतवान् सीता फलं क्रेष्यति तदर्थं सीता विपणिं गमिष्यति सीता फलं क्रेतुं विपणिं गमिष्यति अतः अत्र पश्यतु द्वितीया क्रिया प्रथमे वाक्ये भूतकाले अस्ति द्वितीये वाक्ये तु भविष्यत्काले अस्ति सो द्वितीया क्रिया कैन बी इन एनी टेंस प्रथमा क्रिया तु सर्वदा भविष्यत्काले एव भवति अत्र अन्यः विशेषः ज्ञातव्यः क्त्वा प्रत्ययस्य विषये वयं किम् उक्तवन्तः द्वयोः क्रिययोः कर्तारौ समानौ एव भवेतां तदा एव क्त्वा नो चेत् ल्यप् प्रत्ययस्य प्रयोगः भवितुम् अर्हति परन्तु तुमुन् प्रत्ययस्य विषये तादृशं नास्ति तुमुन् प्रत्ययस्य प्रयोगे द्वयोः क्रिययोः कर्तारौ भिन्नौ अपि भवितुम् अर्हतः यथा रामः पठिष्यति तदर्थं कृष्णः रामं पुस्तकं ददाति प्रथमायाः क्रियायाः कर्ता अस्ति रामः द्वितीयायाः क्रियायाः कर्ता अस्ति कृष्णः मिलित्वा किं भवति कृष्णः रामं पठितुं पुस्तकं ददाति तत्र रामाय इति भवेत् कृष्णः रामाय पुस्तकं ददाति कृष्णः रामाय पठितुं पुस्तकं ददाति रामम् इति सम्यक् नास्ति रामाय पठितुं पुस्तकं ददाति अतः द्वयोः क्रिययोः कर्तारौ भिन्नौ स्तः चेदपि तत्र तुमुन् प्रत्ययस्य प्रयोगः भवितुम् अर्हति तुमुन् प्रत्ययस्य इट्त्वम् अस्ति सेट् अस्ति तुमुन् प्रत्ययः अतः पठ तत्र पठितुं तत्र इकारस्य आगमः भवति यथा क्त्वा ल्यप् प्रत्ययान्तशब्दाः अव्ययानि सन्ति तादृशं तुमुन् प्रत्ययान्तशब्दाः अपि अव्ययानि सन्ति यथा रामः पठितुं गच्छति बालिके पठितुं गच्छतः वयं पठितुं गच्छामः एतादृशं तुमुन् प्रत्ययान्तशब्दाः अपि अव्ययानि सन्ति तुमुन् प्रत्ययस्य विषये अपि इदानीं प्रक्रियायाः चर्चां न कुर्मः अनन्तरं कस्मिंश्चित् दिने पश्यामः एतत् सर्वमस्ति तुमुन् प्रत्ययस्य विषये संशयाः सन्ति चेत् पृच्छन्तु नो चेत् ल्युट् प्रत्ययस्य विषये पश्यामः अस्तु तर्हि ल्युट् प्रत्ययस्य विषये पश्यामः सो वी हैव कवर्ड 7 सो फार ल्युट् प्रत्ययः क्रियायाः भावं दर्शयितुं भवति सर्वेभ्यः धातुभ्यः क्रियायाः भावं दर्शयितुं द एक्ट ऑफ डूइंग समथिंग क्रियायाः भाव द एक्शन और द एक्ट ऑफ डूइंग समथिंग क्रियायाः भावं दर्शयितुं सर्वेभ्यः धातुभ्यः ल्युट् प्रत्ययः भवति ल्युट् इत्यत्र लकार टकारौ अनुबन्धौ अतः लुप्येते शेषः यु तस्य अन इति आदेशः भवति अतः पठ इति पठन लेख लिख लेखन एंड सो ऑन रूपनिर्मितेः सामान्य नियमः कः धातौ गुणादेशं कृत्वा अनन्तरं अन इति योजयतु सो रिमेंबर वी डिड सेम थिंग फॉर अनियर exactly same thing you want to do for the lut pratyaya now here you can actually find out some similarity the pratyaya aniyar and the pratyaya ana they sound similar the actual prakriya is also pretty similar so ni plus lut ni plus ana tatra ne gunadesha bhavati plus ana nayana bhu bhavana kru करण णत्वं भवति लिख लेखन गुणादेश इत्युक्ते किम्
अन्तिम इकार इकारस्य इकारः, उकार उकारस्य उकारः, ऋकार ऋकारस्य अर् तथा उपधाभूतस्य इकार उकार ऋकारयोः ऋकाराणां क्रमेण एकार ओकार अर् इति आदेशः ये भवन्ति तेषां नाम गुणादेश। ल्युट् प्रत्ययान्त शब्दाः सर्वदा नपुंसकलिङ्गे एव भवन्ति। सो यू कैनॉट हैव अ पुल्लिंग एंड स्त्रीलिंग फॉर्म्स ऑफ ल्युट् प्रत्ययान्त शब्द यथा नयनं, भवनं, करणं, लेखनं एंड सो ऑन। ल्युट् प्रत्ययान्त शब्दानां प्रयोगः क्रियायाः भावं दर्शयितुं भवति, अतः सामान्य रूपेण क्रू धातोः योजनं कृत्वा क्रियां दर्शयितुं शक्यते। यथा रामः लिखति, रामः लेखनं करोति, कृष्णः शृणोति, कृष्णः श्रवणं करोति। क्रियापदस्य विभज्य प्रयोगम् इति वयं प्रारम्भिकस्तरीय संस्कृतवर्गेषु यत् पठितवन्तः तस्मिन् प्रयोगे ल्युट् प्रत्ययान्त शब्दस्य प्रयोगः भवति। रामः किमपि पुस्तकं लिखति, रामः पुस्तकस्य लेखनं करोति इति तत्र वाक्यपरिवर्तनं भवति। So there is one more thing that I want to tell at this stage. एतेषां सर्वेषां प्रत्ययानाम् अन्ये अपि केचन अर्थाः सन्ति, परन्तु तेषां विषये अद्य न पश्यामः। ये अर्थाः सामान्यरूपेण प्रयुक्ताः सन्ति, the most important meaning that is associated with a pratyaya is what we are going to discuss today. प्रत्येकस्य प्रत्ययस्य भिन्नाः भिन्नाः अर्थाः भिन्नासु अवस्थासु सन्ति। यथा ल्युट् प्रत्ययस्य अन्यः अपि एकः अर्थः अस्ति, क्रियते अनेन इत्युक्ते इंस्ट्रूमेंट। द तृतीया विभक्ति is what we typically in the sup pratyayas, the tritiya vibhakti that we use, that can be also represented by the lut pratyaya. Kriyate anena ityasmin arthe api lut iti bhavati. Yatha likhyate anena sa lekhani. So in that case the lut pratyaya is not really napumsakalinga, but that's a totally different usage. We are not going to talk about that usage right now. Whatever is the most important usage for all these pratyayas, tasya eva vishaye charcha bhavati. परन्तु एतत् स्मरन्तु यत् प्रत्येकस्य प्रत्ययस्य एकः तु सामान्यः अर्थः अस्ति, अन्ये अपि केचन अर्थाः सन्ति येषां केषुचन स्थलेषु प्रयोगः कृतः दृश्यते। सो आर देयर एनी क्वेश्चन्स अबाउट ल्युट्? प्रश्नाः सन्ति चेत् वदन्तु। ह्यस्तनकक्षायां गौ प्लस् अनियर् इति प्रायेण गमन इति प्राप्तम् अन्ततो गत्वा, अत्रापि गमनं करोति इत्यत्र गमनम् इति पदस्य को प्रत्ययः इति ज्ञातव्यं। ल्युट् वा अन्यत् वा ह्यस्तन प्रत्ययः वा? कः गमन इति आसीत्? गमन अनियर् आसीत् किल? गमनीय गमन इति प्राप्तम्। अत्रापि नयन, भवन, करण, लेखन इति अस्ति। गमन इति प्राप्तम्? दृश्यांशः न आसीत् मम समीपे, अतः इदानीं न स्मरामि। गमनं ल्युट् एव, ह्यः नास्ति। ह्यस्तन वयं किं दृष्टवन्तः? किं दृष्टवन्तः? ण्वुल् तत्र न भवति, तृच् तु गन्ता इति भवति, तव्यत् गन्तव्यं भवति, अनियर् तु गमनीयं भवति। गमन कुत्र वयं दृष्टवन्तः? न दृष्टवन्तः। जनरल प्रक्रिया, नॉट स्पेसिफिक प्रत्यय, प्रक्रिया। प्रक्रियायां दृष्टं वा? Which प्रक्रिया? Sorry, I don't remember. I don't think I told about gaman at all. गमन भवता उक्तं ह्यः, तत्तु स्मरामि अहं, परन्तु कुत्र इति न स्मरामि। भवतु। नयन इति सर्वदा नयन इति नपुंसकलिङ्गे भवन, करण, लेखन इत्यादि पदानां नपुंसकलिङ्गे भवति, तदा तु ल्युट् एव भवति इति ज्ञातव्यं प्रायेण। अस्तु, स्मरति, भवती स्मरति चेत् ईमेल् द्वारा पृच्छतु, अहम् उत्तरं ददामि। अन्यः प्रश्नः अस्ति चेत् वदतु, नो चेत् अग्रिमप्रत्ययं पश्यामः। अस्तु, तर्हि अग्रे गच्छामः। इदानीं क्तवतु प्रत्ययस्य विषये पश्यामः।
अत्र क्तवतु इति उकारः तत्र सानुनासिकः अस्ति, सो वी यूजुअली डोंट राइट, वयं प्रायः तादृशं न लिखामः, केवलं क्तवतु इति लिखामः, परन्तु तत्र किं स्मर्तव्यं, क्तवतु इति तत्र उकारः अनुनासिकः अस्ति, अतः तस्य अनुबन्धसंज्ञा भवति, लोपः च भवति। कर्तुः विशेषणम् अस्मिन् अर्थे भूतकालं दर्शयितुं सर्वेभ्यः धातुभ्यः क्तवतु प्रत्ययः भवति। सो कर्ता अस्ति, तस्य विशेषणरूपेण अयं शब्दः आगच्छति केवलं भूतकालं दर्शयितुं। यथा रामः वनम् अगच्छत् इत्युक्ते रामः वनं गतवान् इत्यत्र गतवान् इति रामः इति कर्तृपदस्य विशेषणम् अस्ति। रामः गतवान्, कः गतवान्, रामः गतवान्, अतः गतवान् इति विशेषणं, रामः इति विशेषं, कर्तुः विशेषणम् अस्मिन् अर्थे भूतकालं दर्शयितुं सर्वेभ्यः धातुभ्यः क्तवतु प्रत्ययः भवति। कृष्णः शिवम् अवन्दत, कृष्णः शिवं वन्दितवान्, अतः परस्मैपदी अपि तदेव रूपं, आत्मनेपदी धातुः अस्ति चेदपि तादृशम् एव रूपं भवति। कृष्णः शिवम् अवन्दत, कृष्णः शिवं वन्दितवान्। अयमपि सेट् प्रत्ययः, अतः यत्र आवश्यकं तत्र इडागमः भवति। पुल्लिङ्गे एते शब्दाः भगवत् शब्दवत् चलन्ति, भगवान् भगवन्तौ भगवन्तः, गतवान् गतवन्तौ गतवन्तः। स्त्रीलिङ्गे नदी शब्दवत् चलन्ति, गतवती गतवत्यौ गतवत्यः। नपुंसकलिङ्गे जगत् शब्दवत् चलन्ति, जगत् जगति जगन्ति, गतवत् गतवती गतवन्ति, एतादृशानि तस्य रूपाणि भवन्ति। स्त्रीलिङ्गरूपं प्राप्तुं त इत्यस्य स्थाने ति इति स्थापयामश्चेत् रूपं सिद्ध्यति। यथा गतवान् गतवती, पठितवान् पठितवती, ज्ञातवान् ज्ञातवती, कथितवान् कथितवती, एतादृशं रूपाणि भवन्ति। तवतु प्रत्ययान्त शब्दस्य प्रयोगः क्रियां दर्शयितुम् अपि भवति, कर्तृपदस्य विशेषणरूपेण अपि भवति। एतद् इदानीं स्पष्टीकरिष्यामि। तवतु प्रत्ययस्य प्रयोगः क्रियां दर्शयितुं भवति, नो चेत् कर्तृपदस्य विशेषणरूपेण भवति। क्रियां दर्शयितुं कथं भवति पश्यामः। शिष्यः पाठं पठितवान्, सो इट् इस् एक्चुअली कर्तृपदस्य विशेषणमेव, सर्वत्र कर्तृपदस्य विशेषणं तु अस्ति एव, परन्तु मूलरूपेण क्रियां दर्शयितुं भवति तस्य प्रयोगः अत्र कृतः अस्ति। शिष्यः पाठम् अपठत् इत्युक्ते शिष्यः पाठं पठितवान्। वृक्षात् फलं पतितवत्, वृक्षात् फलम् अपतत्, वृक्षात् फलं पतितवत्। सीता रामेण सह वनं गतवती, कृष्णः कंसं हतवान्। अनेन प्रकारेण तस्य क्रियां दर्शयितुं प्रयोगः कृतः दृश्यते। इदानीं विशेषणरूपेण कथं भवति पश्यामः। कंसं हतवन्तं कृष्णं प्रणमामि। अत्र हतवन्तम् इति कंसशब्दस्य विशेषणम् अस्ति। अत्र वाक्यद्वयम् अस्ति मूलरूपेण। कृष्णः कंसं हतवान्, तं कृष्णम् अहं प्रणमामि। मिलित्वा किं भवति, कंसं हतवन्तं कृष्णम् अहं प्रणमामि। क्षम्यतां, कृष्ण शब्दस्य विशेषणमस्ति, कृष्णं प्रणमामि। कंसं हतवन्तं, कृष्णः हतवान्, तस्य विशेषणरूपेण हतवन्तं कृष्णं प्रणमामि। याचितवते भिक्षुकाय सः धनम् अयच्छत्। अत्रापि वाक्यद्वयं, भिक्षुकः याचितवान्, तस्मै सः धनम् अयच्छत्। चतुर्थीं कुर्मश्चेत् याचितवते भिक्षुकाय सः धनम् अयच्छत्। हसितवतः साधोः फलं स्वीकरोतु, साधुः हसितवान् तस्मात् फलं स्वीकरोतु, हसितवतः साधोः फलं स्वीकरोतु। गृहं गतवत्याः बालिकायाः किं नाम, बालिका गृहं गतवती, तस्याः नाम किम्। मिलित्वा गृहं गतवत्याः बालिकायाः नाम किम्। अतः सर्वत्र अत्र यत्र यत्र प्रथमवाक्यस्य कर्तृपदं संपूर्णवाक्ये अन्यस्यां विभक्तौ गच्छति। सो ओरिजिनल सेंटेंस मध्ये, ओरिजिनल वाक्येषु तत्र कर्ता एव आसीत्, परन्तु यत्र नूतनवाक्यसिद्धिः भवति तत्र तु अन्यस्यां विभक्तौ तत्र सः शब्दः दृश्यते। यथा
बालिका गृहं गतवती तत्र तु प्रथमायामेव अस्ति, परन्तु गृहं गतवत्याः तत्र षष्ठी विभक्त्यां गच्छति। अतः येषु उदाहरणेषु कर्तृपदस्य विशेषणरूपेण क्तवतु प्रत्ययान्तशब्दस्य प्रयोगः कृतः दृश्यते। सामान्यवाक्येषु तु यत्र यत्र कर्ता प्रथमायामेव अस्ति तत्र तत्र कर्तृपदस्यैव विशेषणम् अस्ति, परन्तु क्रियायाः अर्थे तस्य प्रयोगः कृतः दृश्यते। यथा शिष्यः पाठं पठितवान् and so on. So we'll go to kta pratyaya. I hope there are no questions here. If there are any questions, you prashnaः santi chet vadantu. So ktavatu यथा वयं ktavatu प्रत्ययस्य विषये दृष्टवन्तः यत् ktavatu इति कर्तृपदस्य विशेषणं भूतकाले अस्ति, तथैव क्त इति कर्मपदस्य विशेषणं भूतकाले अस्ति। सो कर्तृपदस्य विशेषणं भूतकाले कालं दर्शयितुं, कर्मपदस्य विशेषणं भूतकालं दर्शयितुं कर्मणि तथा भावे प्रयोगे क्त प्रत्ययः भवति। रामः पाठम् अपठत्, रामेण पाठः अपठ्यत, रामेण पाठः पठितः। Because it is the visheshan of karma, we have to go in karmani prayoga. If it is a visheshan of karta, we will stay back in kartari prayoga. रामेण पाठः पठितः। अत्र पठितः इति पाठः इत्यस्य विशेषणम् अस्ति। पाठः इति कर्मपदं कर्मणि प्रयोगे प्रथमायाम् आगच्छति। अयमपि सेट् प्रत्ययः अस्ति, अतः तत्रापि अयं नियमः सेट् धातुषु, this is I think त्रिच् प्रत्ययात् पूर्वं I think I did a copy paste. सामान्य रूपेण सेट् धातुषु क्त प्रत्ययात् पूर्वम् इकारस्य आगमः भवति, अनिट् धातुषु न भवति. So there is a typing mistake, I think I just copy pasted that slide. सेट् धातुषु आगमः भवति, अनिट् धातुषु आगमः न भवति. I'll fix this later on. धातोः क्तवतु प्रत्ययान्त रूपं कृत्वा वत् इति निष्कासयामश्चेत् क्त प्रत्ययान्त रूपं भवति. So क्त and ktavatu, they are very similar. You just create tavatu pratyayanta form, then get rid of that vat present at the end, and then you will get the kt pratyayanta form. Because it is akaranta shabda, rupani api sulabhani santi. पुल्लिंगे राम शब्दवत्, स्त्रीलिंगे माला शब्दवत्, नपुंसकलिंगे फल शब्दवत् रूपाणि भवन्ति. स्त्रीलिंग रूपं प्राप्तुं त इत्यस्य स्थाने ता इति स्थापयामश्चेत् रूपं सिद्ध्यति. पठितः, पठिता, पठितम् एतादृशानि रूपाणि भवन्ति. अत्रापि क्रियां दर्शयितुं प्रयोगः कृतः दृश्यते, नो चेत् कर्मपदस्य विशेषणरूपेण प्रयोगः कृतः दृश्यते. उदाहरणानि पुनः पश्यामः. शिष्येण पाठः पठितः, फलेन वृक्षात् पतितं, रामेण सह सीतया वनं गतं, कृष्णेन कंसः हतः. एतेषु सर्वेषु उदाहरणेषु क्रियायाः अर्थस्य रूपेण क्त प्रत्ययान्त शब्दस्य प्रयोगः कृतः दृश्यते. कालिदासेन लिखितं काव्यम् अहं पठामि. अत्र तु लिखितम् इति कर्मपदस्य विशेषणम् अस्ति. कालिदासेन काव्यं लिखितम् इति प्रथमं वाक्यं, तत् काव्यम् अहं पठामि इति अपरं वाक्यं मिलित्वा कालिदासेन लिखितं काव्यम् अहं पठामि. आचार्येण पाठितात् पाठात् प्रश्नं पृच्छतु. तत्र आचार्येण पाठः पाठितः, तस्मात् प्रश्नं पृच्छतु. रमया दृष्टायाः नद्याः नाम किम्? रमया नदी दृष्टा, तस्याः नाम किम्? कृष्णेन उक्तायां गीतायां जीवनस्य सारः दृश्यते. कृष्णेन गीता उक्ता, कर्मपदमस्ति गीता, तस्य विशेषणमस्ति उक्ता. सप्तमी विभक्त्यां गच्छति चेत् कृष्णेन उक्तायां गीतायां जीवनस्य सारः दृश्यते. अनेन प्रकारेण क्त प्रत्ययस्य प्रयोगः अपि क्रियां दर्शयितुं, नो चेत् कर्मपदस्य विशेषणं दर्शयितुं भवति. So it's very simple to remember. ktavatu is for kartari, kta is for karmani, ktavatu is for kartrupadasya visheshanam, kta is for karmapadasya visheshanam. Prashna santi? This all is very simple, but there are some complex things that are going to... अपवादाः सन्ति किल गत्यर्थकधातु. Vadami. So there are going to be some complexities that are going to come. So that's all about whatever simple things were there. Atra agre ये अपवादाः सन्ति तेषां विषये इदानीं वदामि. परन्तु अत्र किं स्मर्तव्यं? कर्तरि प्रयोगः अस्ति चेत् ktavatu, कर्मणि प्रयोगः अस्ति चेत् क्त,
कर्तृपदस्य विशेषणरूपेण क्तवतु, कर्मपदस्य विशेषणरूपेण क्त। इदानीं किमस्ति, यथा महोदय उक्तवान्, क्त प्रत्ययस्य प्रयोगः केषुचन स्थलेषु कर्तरि अपि भवितुं शक्यते। कर्तुः विशेषणम्, as soon as we say it is कर्तरि, it is going to be कर्तुः विशेषणम्। कर्तुः विशेषणम् अस्मिन् अर्थे भूतकालं दर्शयितुं, so this is exactly the same as क्तवतु प्रत्यय only, अकर्मकेभ्यः धातुभ्यः क्त प्रत्ययः भवति। अकर्मक इत्युक्ते सः धातु यत्र कर्मपदं न भवति, यथा फलं पतति, पत इति धातु अकर्मक अस्ति, नो चेत् सीता हसति, हस धातु अकर्मक अस्ति, तत्र कर्मपदस्य उपस्थितिः नास्ति, कर्मपदस्य आवश्यकता नास्ति, कर्मपदस्य प्रयोजनं नास्ति, अतः कर्मपद तत्र न पदं न दृश्यते, अतः एषः अकर्मकः धातुः अस्ति। एतेषु धातुषु कर्तरि प्रयोगे क्त प्रत्ययः भवति। सो दिस इज ऑप्शनल, you can always use ktavatu in kartari, you can always use kta in karmani. In addition to all this, यदि धातुः अकर्मकः अस्ति तर्हि क्तवतु इत्यस्य अर्थे एव क्त इत्यस्य प्रयोगः भवति। सो वृक्षात् फलम् अपतत् इत्यत्र वृक्षात् फलं पतितम् इति अपि वक्तुं शक्नुमः। सो फलम् अपतत् इत्यत्र फलं पतितवान् इति अपि वक्तुं शक्यते, because ktavatu will always come there. In addition, kta kartari can also come there, phalam patitam. Please remember, you can still use karmani kta and say phalena patitam. हाँ वदतु, प्रश्नः अस्ति वा? फलं पतितवान् नास्ति, फलं पतितवत् खलु? वृक्षात् फलं पतितवत्, नो चेत् वृक्षात् फलं पतितं, नो चेत् फलेन पतितम्. So you can still use karmani kta, you can also use ktavatu, and in addition you can use kartari kta. Yanam akashe adayata, yanam akashe dayitam, tesham shaktihi avardhata, tesham shaktihi वृद्धा। एतादृशानि अस्य उदाहरणानि द्रष्टुं शक्यन्ते। So what we saw till now, for सर्वेषां धातूनां कृते कर्तरि प्रयोगे क्तवतु इति भवति, कर्मणि प्रयोगे क्त इति भवति, परन्तु अकर्मकेभ्यः धातुभ्यः in addition to all this कर्तरि प्रयोगे क्त अपि भवति। सर्वत्र भूतकाले एव क्त and क्तवतु in this context are not used in Vartaman Kal. There are some dhatus for which you can use kta in Vartaman Kal also, but that's very rare case. That's kind of an exception. So we will not talk about it. This boundary, please keep this in mind. Ktavatu and kta are used only for Bhutakal. Ktavatu is for Kartari Prayoga. Kta is for Karmani Prayoga. In addition, Akarmakebhya dhatubhya Kartari Prayoge api kta bhavati. अन्यदेकः अपवादः अस्ति। कर्तृविशेषणम् अस्मिन् अर्थे भूतकालं दर्शयितुम्, even if a dhatu is a sakarmak, यदि गत्यर्थकः धातुः अस्ति तत्र अपि कर्तरि प्रयोगः भवति। गत्यर्थक इत्युक्ते धातुः यस्य अर्थः अस्ति गमनं, to go, in some can be run, jump, whatever. If there is an action of going, fly for example, if there is an action of going which is involved in the dhatu, तादृशेभ्यः धातुभ्यः कर्तरि प्रयोगे अपि त प्रत्ययः भवति। उदाहरणं, रामः वनं गतवान्, रामः वनं गतः। So gata is actually sakarmak. Therefore, you cannot apply the first rule that I explained a minute ago. But gata, gama dhatu is gatyarthaka. Ataha tatra द्वितीयं नियमम् अनुसृत्य क्त प्रत्ययस्य प्रयोगः कर्तुं शक्यते। रामः वनं गतवान् इत्युक्ते रामः वनं गतः। सीता शालाम् अधावत्, सीता शालां धाविता, रन टुवर्ड्स द स्कूल। सीता शालाम् अधावत्, सीता शालां धाविता। मूषकौ रोधं
अप्लवेताम, रोध इज बैरियर, प्लवेताम इज टू जंप, मूषकौ रोधम अप्लवेताम, मूषकौ रोधम प्लुतौ। यत्र यत्र धातोः अर्थः गत्यर्थकः अस्ति तत्र तत्र कर्तरि प्रयोगे क्त प्रत्ययः भवति। यत्र यत्र अकर्मकः धातुः अस्ति तत्र तत्र कर्तरि प्रयोगे क्त प्रत्ययः भवति। अदरवाइज नो चेत कर्तरि प्रयोगे क्तवतु, कर्मणि प्रयोगे क्त इति प्रत्यय विभाजनं कृतम् अस्ति। टेक अ मिनिट टू डाइजेस्ट ऑल दिस। अत्र संशय अस्ति चेत् वदन्तु। महोदय, उदाहरणरूपेण सा सूचिता अस्ति इति स्वीकुर्मः चेत् तत्र कर्मपदं नास्ति, सा सूचिता इति एव स्वीकुर्मः। शी वास् इन्फार्म्ड्। न, तत्र सा इत्येव कर्मपदम् अस्ति किल। सा मया सूचिता अस्ति, कर्मप्रयोग कर्मणि प्रयोगः अस्ति किल। मया सा सूचिता अस्ति, अहं तां सूचितवान् इति मूलवाक्यं। तत्र मया सा सूचिता अस्ति इति तस्य कर्मणि प्रयोगः। तत्र ता एव भवेत्। ता एव, किमर्थं कर्मणि क्त अस्ति किल, तदेव। अस्तु, तर्हि अग्रे गच्छामः। सो वी सॉ दैट भूतकाले किमस्ति, भूतकालं, दिस इज अ कॉमन थीम अक्रॉस क्त एंड क्तवतु। सो भूतकालं स्वीकुर्मश्चेत् कर्तृपदस्य विशेषणरूपेण क्तवतु, कर्मपदस्य विशेषणरूपेण क्त इति आगच्छति। इदानीं वर्तमानकालविषये पश्यामः, अनन्तरं भविष्यत्कालविषये पश्यामः। वर्तमानकालं दर्शयितुं कर्तुः विशेषणम् अस्मिन् अर्थे परस्मैपदिभ्यः धातुभ्यः शत्रु प्रत्ययः भवति। सो शत्रु एंड शानच आर इक्वली कॉमन प्रत्यय। तत्र वर्तमानकालं दर्शयितुं कर्तुः विशेषणम् इत्यस्मिन् अर्थे परस्मैपदी धातुभ्यः एव शत्रु प्रत्ययः भवति। यथा रामः पठति इत्यत्र शत्रु प्रत्ययान्त रूपं कुर्मश्चेत् रामः पठन् अस्ति। अत्र शत्रु प्रत्ययस्य रूपं कथं करणीयं तस्य विषये सामान्य नियमः अस्ति। धातोः लट् लकार प्रथम पुरुष बहुवचनस्य रूपं कृत्वा ति नो चेत् ति इत्यस्य स्थाने त इति स्थापयामश्चेत् शत्रु प्रत्ययान्त रूपं सिद्ध्यति। So this is only for परस्मैपदी धातुस्. So all परस्मैपदी धातुस् तेषां प्रथम पुरुष बहुवचनस्य रूपे ति इति आगच्छति, नो चेत् ति इति आगच्छति। तत्र एतेषां स्थाने, एतयोः स्थाने त इति स्थापयामश्चेत् शत्रु प्रत्ययान्त रूपं सिद्ध्यति। पठ, पठन्ति, पठत्, दा, ददति। So da has forms ददाति, दत्तः, ददति, ददति। तत्र ति इत्यस्य स्थाने त इति स्थापयामश्चेत् शत्रु प्रत्ययान्त रूपं सिद्ध्यति। रूपाणि कथं भवन्ति? सो पठत्, ददत्, गच्छत् एतेषां रूपाणि गच्छत् शब्दवत् भवन्ति। गच्छत् इज टिपिकली टॉट इन द शब्द रूपमाला। सो गच्छत् शब्दवत् रूपाणि भवन्ति। गच्छन्, गच्छन्तौ, गच्छन्तः, तथैव पठन्, पठन्तौ, पठन्तः, अनेन प्रकारेण। तत्र एकः अपवादः अस्ति। तृतीयगणस्य धातूनां रूपाणि तु मरुत् शब्दवत् भवन्ति। सो दैट न which comes at the end or in the form like pathan, pathantau, pathantaha, pathantam, pathantau. So nakar that comes in all those places does not come for tritiya ganasya dhatu. So tritiya ganasya dhatunam rupani marut shabdavat bhavanti yatha dadat, dadatau, dadataha. So that's the only exception. In all other cases the forms are same. Wherever that nakara comes in case of gachan, that does not happen if the dhatu is of तृतीय गण। केवलं तृतीय गणस्य धातूनां विषये एव एषः नियमः अस्ति। तत्र शत्रन्त रूपाणि मरुत् शब्दवत् भवन्ति पुल्लिङ्गे, अन्येषां धातूनां तु गच्छत् शब्दवत् भवन्ति। नपुंसकलिङ्गे तु सर्वेषां शब्दानां जगत् शब्दवत् रूपाणि भवन्ति। जगत्, जगति, जगन्ति, पठत्, पठति, पठन्ति। So remember, पठन्ति is also a kriyapada, it is also a namapada. If you are asked
what is the form of pathanti? पठ धातोः वर्तमान कालस्य रूपं तु अस्ति एव पठन्ति, परन्तु पठ धातोः शत्रन्तं रूपं कुर्मश्चेत् तत्र नपुंसकलिङ्गे प्रथमा द्वितीया बहुवचनं यदस्ति तदपि पठन्ति इति एव अस्ति। एतत् स्मर्तव्यम्। एतद् अभवत् पुल्लिङ्गविषये, नो चेत् नपुंसकलिङ्गविषये। इदानीं स्त्रीलिङ्गविषये पश्यामः। So there are some complex rules regarding how to create the strilinga forms of the shatru pratyaya. They are very important, so please remember them thoroughly well. Strilinga rupeshu kim karaniyam? So it depends on the gana of the dhatu. Yadi dhatoho prathamaha chaturthaha no chet dashamaha ganaha asti, यदि धातुः प्रथमगणस्य अस्ति नो चेत् चतुर्थगणस्य अस्ति नो चेत् दशमगणस्य अस्ति, तर्हि पुल्लिङ्गरूपं कृत्वा त इत्यस्य स्थाने ति दीर्घन्ति इति स्थापयामः। यथा पठ प्रथमगणस्य अस्ति पठत् पठन्ति, नृत चतुर्थगणस्य अस्ति नृत्यत् तत्र नृत्यन्ति, शूर दशमगणस्य अस्ति चोरयत् तत्र चोरयन्ति। अतः प्रथम चतुर्थ दशमगणस्य धातु अस्ति चेत् तत्र स्त्रीलिंग रूपे ति इति भवति। So there is a nakara and then there is a ti and then the forms will be like the shabda nadi. If the dhatu is of the shasthama gana or if it is a dvitiya gana and it is an akaranta dhatu, यदि षष्ठगणस्य धातु अस्ति नो चेत् द्वितीयगणस्य आकारान्त धातु अस्ति तर्हि त इत्यस्य स्थाने विकल्पेन ति इति भवति नो चेत् ति इति भवति। So you can either add a nakara or you can decide not to add a nakara. संपूर्ण रूपेण वक्तु इच्छा विवक्षा एव तत्र आगच्छति। If you want you can add a nakara, if you don't want नकारस्य प्रयोगः मा करोतु। तत्र द्वे अपि रूपे तत्र सुष्ठु स्तः। अतः उदाहरणं किं? लिखत्, लिख इति षष्ठगणस्य धातु अस्ति, लिखत् लिखन्ति नो चेत् लिखति। या इति द्वितीयगणस्य आकारान्त धातुः। देयर आर 14 such धातुः 14 चतुर्दश धातवः सन्ति ये द्वितीयगणे सन्ति आकारान्ताः सन्ति, तेषां विषये एषः नियमः प्रयोक्तव्यः। द्वितीयगणस्य आकारान्तः धातुः यदि अस्ति तर्हि तत्र विकल्पेन ति इति भवति। सो यात् विल बिकम याति और यान्ति। द्वितीयगणस्य सर्वेषां धातूनां विषये एषः नियमः नास्ति, केवलं ये चतुर्दश धातवः आकारान्ताः सन्ति तेषां विषये एव अस्य नियमस्य प्रयोगः भवति। सो फॉर 1, 4 and 10 you always add a nti. For 6 and for some 14 dhatus of dvitiya gana you optionally add a ti or you add a ti. For all the remaining cases you only add a ti. So it's very simple, you have to either add a ti or you have to add a ti, and you know where to do what. For 1, 4 and 10 तत्र नकारः स्थापनीयः एव। षष्ठगणः अस्ति नो चेत् द्वितीयगणस्य आकारान्तः धातुः अस्ति चेत् विकल्पेन नकारः आगच्छति, अन्यत्र सर्वत्र नकारः न आगच्छति। कुर्वत् कुर्वति, शृण्वत् शृण्वति, जानत् जानति, एतादृशं रूपाणि भवन्ति। एते सर्वे शब्दाः नदी शब्दवत् एव चलन्ति, यथा पठन्ति पठन्त्यौ पठन्त्यः एतादृशम्। So let's see some examples and then I'll check if you have any questions. गच्छन् रामः फलं क्रीणाति, रामः गच्छति सः फलं क्रीणाति, गच्छन् रामः फलं क्रीणाति। बिभ्यतं चौरं द्वारपालः ताडयति, चौरः बिभ्यति, चौरः बिभेति, तत्र चौरं द्वारपालः ताडयति। बिभ्यतं चौरं द्वारपालः ताडयति, बिभेति बिभीतः बिभ्यति आर द फॉर्म्स। हसन्त्या बालिकया सह कः वदति, बालिका हसन्ति तया सह कः वदति, हसन्त्या बालिकया सह कः वदति। गीतां वदते कृष्णाय नमः। So you can combine the sentences as I am talking, and once you combine the sentence, the shatru, which is now the visheshana of the kartrupada, can go in any vibhakti. This is exactly same as what we saw in the ktavatu pratyay. Geetam vadate krishnaya namaha.
वहन्त्याः नद्याः मत्स्याः प्रवन्ति, प्रवन्ति इस् टू जम्प आउट, वहन्त्याः पंचमी अस्ति, वहन्त्याः नद्याः मत्स्याः प्रवन्ति, यातां साधूनां दर्शनं प्राप्नुमः, पततोः वृक्षयोः पर्णानि न सन्ति, सप्तमी अस्ति, पततोः वृक्षयोः पर्णानि न सन्ति। एतादृशं भिन्नासु विभक्तिषु शत्रुप्रत्ययान्त शब्दस्य प्रयोगं कर्तुं शक्यते। अत्र एकः अन्यः विशेषः ज्ञातव्यः। प्रायः जनाः चिन्तयन्ति शत्रुप्रत्ययः इत्युक्ते प्रेजेंट कंटिन्यूअस इति किमपि अस्ति। यथा रामः गच्छति इत्युक्ते राम गोज एंड रामः गच्छन् अस्ति इत्युक्ते राम इज गोइंग। So I have seen many people, even I had this kind of misconception a couple of months ago, couple of years ago. So this is not at all the case. संस्कृत भाषायां प्रेजेंट कंटिन्यूअस इति किमपि भिन्नं नास्ति। आंग्ल भाषायां तत्र प्रेजेंट कंटिन्यूअस सिंपल प्रेजेंट एतादृशाः भेदाः सन्ति। संस्कृत भाषायां केवलम् एकः एव लट्लकारः नो चेत् वर्तमानकालः अस्ति। सो रामः गच्छति, रामः गच्छन् अस्ति, उभयोः वाक्ययोः अर्थौ समानौ एव स्तः। इवन इफ यू वांट टू ट्रांसलेट राम गोज, यू हैव टू से रामः गच्छति और रामः गच्छन् अस्ति। And even if you want to say Ram is going, still you have to say Ramah gacchati or Ramah gacchan asti. Tatra shatru pratyasya arthah present continuous iti kimapi nasti. Tatra lat lakarasya arthe eva shatru pratyantasya prayogah bhavati iti smartavyam. Atra prashnah santi chet vadantu. अस्तु तर्हि अग्रे गच्छामः। शानच् प्रत्ययस्य विषये पश्यामः। So whatever we studied for shatru was for the parasmaypada, and equivalents can be drawn for atmanepada शानच् प्रत्ययस्य विषये। कर्तुः विशेषणम् अस्मिन् अर्थे वर्तमानकालं दर्शयितुम् आत्मनेपदिभ्यः धातुभ्यः शानच् प्रत्ययः भवति। वृक्षः वर्धते, वृक्षः वर्धमानः अस्ति। So how do you create a form? धातोः लट् लकारस्य प्रथम पुरुष द्विवचनस्य रूपं करणीयम्। So remember that for shatru you did prathama purusha bahuvachan. For shanach you have to do prathama purusha द्विवचनस्य रूपम्। तत्र शत्रु प्रत्यये वयं किं दृष्टवन्तः? When you do prathama purusha bahuvachan, it can either end up in ti, like patati patata patanti, or it can end up in ti, यथा ददाति दत्तः ददति। अत्रापि लट् लकारस्य प्रथम पुरुषस्य द्विवचनं रूपं कुर्मश्चेत् it can end up in एते or it can end up in आते नो चेत् इते। यथा वन्दते, वन्देते, वन्दन्ते, तत्र एते इति अस्ति। नो चेत् दत्ते, ददाते, ददते, तत्र आते इति अस्ति। सो इफ इट कम्स, इफ देयर इज एते, तस्य स्थाने मान इति स्थापयतु। इफ इट इज आते, तस्य स्थाने आन इति स्थापयतु। वन्द, वन्दते, वन्देते, वन्दन्ते, सो वन्देते, तत्र एते इति अस्ति, तस्य स्थाने मान इति आगच्छति। शी धातु शेते, शयाते, शेरते, आते इति अस्ति, तस्य स्थाने आन इति आगच्छति। सो फॉर शानच् प्रथम पुरुष द्विवचनस्य रूपं कृत्वा एते इत्यस्य स्थाने मान इति स्थापयामश्चेत्, नो चेत् आते इत्यस्य स्थाने आन इति स्थापयामश्चेत्, तत्र शानच् प्रत्ययान्त रूपं सिद्ध्यति। इते इति किमर्थम् उक्तमस्ति? जानाते, जानीते, जानते। सो नवमगणस्य धातु अस्ति चेत् तत्र इते इति आगच्छति। तत्रापि इते इत्यस्य स्थाने आन इति स्थापयामः। जानीते, जानान इति रूपं सिद्ध्यति। सो इट्स इंपॉर्टेंट टू रिमेंबर दैट प्रथम चतुर्थ षष्ठ दशम गणस्य धातूनां मान इति अन्ते आगच्छति। सो ऑल 1 4 6 and 10 they will have एते at the end, so there will be mana. For rest of the verbs there will be an at the end. अन्येषां गणानां धातूनां शानच् प्रत्ययान्त रूपाणि आन इत्यन्तानि सन्ति। पुल्लिंगे राम शब्दवत्, स्त्रीलिंगे रमा शब्दवत्, नपुंसकलिंगे फल शब्दवत् एते सर्वे शब्दाः चलन्ति।
यथा भाषमाणः कृष्णः गीतां कथयति। कृष्णः भाषते, कृष्णः भाषमाणः अस्ति, सः गीतां कथयति। शयानं रामं माता पश्यति। रामः शेते, तं माता पश्यति। रामः शयानः अस्ति, तं माता पश्यति। मिलित्वा शयानं रामं माता पश्यति। तादृशमेव सेवमानेन शिष्येण आशीषः प्राप्ताः। नृत्यं कुर्वाणाय शिवाय नमः। जानानेभ्यः आचार्येभ्यः ज्ञानं स्वीकरोमि। Exactly like that, you create two sentences and you combine them. कृष्णः कृष्णं सखायं मन्वानस्य नित्यं जयः। वर्धमाने वृक्षे पुष्पाणि प्रफुल्लितानि। वृक्षः वर्धमानः अस्ति, वर्धते इति अर्थः। वर्धमानः अस्ति, तस्मिन् वृक्षे पुष्पाणि प्रफुल्लितानि सन्ति। अतः वर्धमाने वृक्षे पुष्पाणि प्रफुल्लितानि सन्ति। एतादृशं कर्तरिप्रयोगे वर्तमानकाले परस्मैपदिभ्यः धातुभ्यः शत्रुप्रत्ययः, आत्मनेपदिभ्यः धातुभ्यः शानच् प्रत्ययः, कर्तृपदस्य विशेषणं वर्तमानकाले एव भवति। प्रश्नाः सन्ति वा? अस्तु, अग्रे गच्छामः। अतः वयं भूतकालविषये दृष्टवन्तः, वयं वर्तमानकालविषये दृष्टवन्तः, इदानीं भविष्यत्कालविषये पश्यामः। तत्र अपि शत्रुशानचप्रत्ययोः प्रयोगः एव भवति, परन्तु तस्मात् पूर्वं स्य इति आगच्छति। कर्तुः विशेषणम् अस्मिन् अर्थे भविष्यत्कालं दर्शयितुं, so all the clauses are same except that instead of vartaman kal we have put bhavishyat kal here. कर्तुः विशेषणम् अस्मिन् अर्थे भविष्यत् कालं दर्शयितुं परस्मैपदिभ्यः धातुभ्यः स्य प्लस शत्रु, आत्मनेपदिभ्यः धातुभ्यः स्य प्लस शानच्. So it's exactly same, just replace वर्तमान काल by भविष्यत् काल. रामः पठिष्यति, रामः पठिष्यन् अस्ति. If you say रामः पठति, you will say रामः पठन् अस्ति. Instead of that you say रामः पठिष्यति, रामः पठिष्यन् अस्ति. रामः वन्दिष्यते, रामः वन्दिष्यमाणः अस्ति. रामः वन्दते, रामः वन्दमानः अस्ति. रामः वन्दिष्यते, रामः वन्दिष्यमाणः अस्ति. अत्र रूपनिर्मितिः कथं भवति? So now see, अत्र प्रथमपुरुष एकवचनस्य रूपं करणीयं। धातोः लृट् लकारस्य भविष्यत्काल अस्ति, so you have to use लृट् लकार. प्रथमपुरुष एकवचनस्य रूपं कृत्वा ति इत्यस्य स्थाने त तथा ते इत्यस्य स्थाने मान इति स्थापयामश्चेत् रूपं सिद्ध्यति. So it's actually simple. There are no multiple cases. You have to use ta for for parasmaipadi dhatu, and for atmanepadi dhatu you have to use mana. यथा पठ पठिष्यति पठिष्यत्, लभ लप्स्यते लप्स्यमान. एतेषां रूपाणि शत्रुशानच् प्रत्ययान्त शब्दवत् एव भवन्ति. So these are sya plus shatru, sya plus shanach. So they will run exactly like how the corresponding shatru or shanach pratyanta shabda will run. So some examples. Khagaha akashe daishyamanaha asti. So khagaha akashe daishyate, daishyamanaha asti. Kamsam hanishantam krishnam aham drakshami. So krishnaha kamsam hanishyati, tam krishnam aham drakshami. Krishnam kamsam hanishantam krishnam अहम द्रक्ष्यामि. कलियुगे भविष्यता कल्किना दुष्टाः मर्दयिष्यन्ते. कल्की कलियुगे भविष्यति, तेन दुष्टाः मर्दयिष्यन्ते. So you can convert the first sentence first. कल्की कलियुगे भविष्यमाणः भविष्यन् अस्ति, तेन दुष्टाः मर्दयिष्यन्ते. Combine together. कलियुगे भविष्यता कल्किना, just like भगवत भगवता, भविष्यत भविष्यता, भविष्यता कल्किना दुष्टाः मर्दयिष्यन्ते. विजयिष्यमाणाय विष्णवे नमः. वर्धिष्यमाणात् मर्दयिष्यन्ते चेत् किं? क्षम्यतां. What did you ask? मर्दयिष्यन्ते
मर्दयिष्यन्ते इति चेत् किम्? To kill, to get rid of, to kill. विजयिष्यमाणाय विष्णवे नमः. सो विजयते इति आत्मनेपदी धातुः अस्ति. विष्णुः विजयिष्यते, विजयिष्यमाणाय विष्णवे नमः. वर्धिष्यमाणात् अस्मात् वृक्षात् फलानि न चेतव्यानि. वनं गमिष्यन्त्याः सीतायाः जनैः पूजा कृता. विश्वरूपम् ईक्षिष्यमाणे अर्जुने आरंभे मोहः जातः. So you don't see Sya plus Shatru and Sya plus Sanach that frequently. I don't think they are even taught in the basic classes of the introductory courses of Sanskrit. But these are mandated by grammar, and you do see their application at some places, if not a lot of places. अतः अनेन प्रकारेण भविष्यत् काले अपि कर्तृपदस्य विशेषणरूपेण स्य प्लस शत्रु तथा स्य प्लस शानच् एतयोः प्रत्यययोः प्रयोगः भवति. प्रश्नाः सन्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः. अत्र द्वितीयवाक्यस्य आङ्ग्ल अनुवादः कथं भवितुम् अर्हति? उदाहरणं कंसम् अनिश्यन्तं कृष्णम् अहं दृश्यामि. I'll see Krishna who will be killing Kamsa. अस्तु. भविष्यत्काले कंटिन्यू इत्युक्ते प्रेसेंट कंटिन्यूअस शत्रुशानच् नास्ति इति उक्तं भवता, किन्तु तदानीं सः एकं कार्यं करिष्यति तस्मिन् क्षणे, तदहं द्रक्ष्यामि इति. तदेव, तदहं द्रक्ष्यामि. सो तस्मिन् क्षणे एव, सो यू कैन से ही विल किल तस्मिन् क्षणे, नो चेत् यू कैन जस्ट से ही विल किल. कुत्रापि तत्र स्य प्लस शत्रु स्य प्लस शानच् अस्य प्रयोगः भवितुं शक्यते. अस्तु अस्तु. अहं चिन्तयामि मेघदूते एकवारम् एतादृशप्रयोगं दृष्टवान्. कः अस्ति प्रयोगः? न स्मरामि, अहम् अनन्तरं सूचयिष्यामि. प्रथमवाक्ये अस्ति इति आगच्छति, परन्तु तद् भविष्यत्काले एव भविष्यति खलु. खगा आकाशे दृश्यमाणः भविष्यति इति वक्तुं शक्यते. सम्यक्. भविष्यति इति प्रायः अधिकं युक्तम् अस्ति. खगः आकाशे दृश्यमाणः भविष्यति. सम्यक्. अन्यः प्रश्नः अस्ति चेत् वदतु. नो चेत् अग्रे गच्छामः. अतः एतत् सर्वं तु कर्तृपदस्य विशेषणरूपेण अभवत्. सो लेट्स् टेक अ रीकैप व्हाट ऑल वी सॉ. भूतकालं स्वीकुर्मश्चेत् कर्तृपदस्य विशेषणरूपेण क्तवतु इति आगच्छति. कर्मपदस्य विशेषणरूपेण क्त इति आगच्छति. केषुचन स्थलेषु कर्तृपदस्य विशेषणरूपेण क्त इति आगच्छति. सो दैट्स ऑल अबाउट द भूतकाल. इदानीं वर्तमानकालं पश्यामश्चेत् कर्तृपदस्य विशेषणरूपेण शत्रु और शानच्. We have not yet seen about karmapada at all. Then we went to bhavishyat kal, and in bhavishyat kal कर्तृपदस्य विशेषणरूपेण स्य प्लस शत्रु तथा स्य प्लस शानच् इति भवति. इदानीं वर्तमानकाले कर्मपदस्य विशेषणरूपेण किं भवति तत् पश्यामः. So you please see the bigger picture. First we started with bhutakala and we did kartrupadasya visheshana and karmapadasya visheshana. Then we went to vartaman kala and then we did kartrupadasya visheshana, shatru and shanach. Now we are doing the karmapadasya visheshana specifically for bhutakal, vartaman kal, sorry, specifically for vartaman kal we are going to do karmapadasya visheshana. कर्मपदस्य विशेषण रूपे शानच् एव प्रत्ययः भवति. सो कर्मपदस्य विशेषण means it will always be कर्मणि. कर्मणि means it will always be आत्मनेपदी. Because it is आत्मनेपदी you cannot use शत्रु, so you have to use only शानच्. तत्र कर्मपदस्य यत् विकरण प्रत्ययः यक् य इति अस्ति तदपि आगच्छति. So this is commonly referred as कर्मणि शानच् in the books. Slightly advanced concept I would say. तत्र यक् plus शानच् एतयोः प्रत्यययोः प्रयोगः भवति. पश्यामः कथं भवति. क्रियायाः कर्म इत्युक्ते कर्मणः विशेषणं, क्रियायाः यत् कर्म तस्य विशेषणम् अस्मिन् अर्थे वर्तमानकालं दर्शयितुं सर्वेभ्यः धातुभ्यः
कर्मणि नो चेत् भावे प्रयोगे यक् प्लस शानच् प्रत्ययः भवति. सो रामेण पाठः पठ्यते, रामेण पाठः पठ्यमानः अस्ति. सो यक्, so that yak will give a ya and then the shanach will give a man. You combine together, pathyamanah asti. So Ramah patham pathati, Ramena pathah pathyate, Ramena pathah pathyamanah asti. How do you create the forms? Dhatoh कर्मणि प्रयोगस्य लट् लकारस्य प्रथमपुरुष एकवचनं कृत्वा ते इत्यस्य स्थाने मान इति स्थापयामः. पठ पठ्यते. So very simple actually. पठ पठ्यते पठ्यमान. क्रू क्रियते क्रियमाण. So it looks pretty difficult. Actually कर्मणि शानच् is a complex concept, but the form is very simple. You create the कर्मणि प्रयोगस्य लट् लकारस्य प्रथमपुरुषे एकवचनं, तत्र ते इत्यस्य स्थाने मान इति स्थापयामश्चेत् रूपं सिद्ध्यति. पठ पठ्यते पठ्यमान. क्रू क्रियते क्रियमाण. एतादृशं रूपं भवति. पुल्लिङ्गे राम शब्दवत्, स्त्रीलिङ्गे रमा शब्दवत्, नपुंसकलिङ्गे फल शब्दवत् तस्य रूपाणि भवन्ति. इदानीं कानिचन उदाहरणानि पश्यामः. So I'm going to walk you through the examples one by one so that it becomes pretty clear. So we start with a simple sentence. Ramah क्षम्यतां बालः पाठं पठति. कर्मणि प्रयोगे किं भवति? बालेन पाठः पठ्यते. Now this is a कर्मणि sentence. You remember the rule that I told. तत्र लट् लकारस्य प्रथमपुरुष एकवचनस्य रूपं कृत्वा तस्य स्थाने मान इति स्थापयामः. बालेन पाठः पठ्यमानः अस्ति. That's all. This is कर्मणि शानच् प्रयोगः. बालेन पाठः पठ्यमानः अस्ति इति वर्तमानकाले एव अस्ति. Because we started with बालः पाठं पठति. वर्तमानकाले अस्ति. कर्मपदस्य विशेषण अस्ति. बालेन पाठः पठ्यमानः अस्ति. बालेन गीता पठ्यमाना अस्ति. बालेन पुस्तकं पठ्यमानम् अस्ति. अनेन रूपे अनेन प्रकारेण वाक्यानि भवन्ति. द्वितीयम् उदाहरणं पश्यामः. रामः यं ग्रन्थं लिखति तम् अहं पठामि. कर्मणि प्रयोगे किं भवति? रामेण यः ग्रन्थः लिख्यते तम् अहं पठामि. सो वॉट एवर, फॉर एग्जांपल लिख तस्य कर्मणि शानच् करणीयमस्ति. अतः तत्र कर्मणि प्रयोगं कृत्वा रामेण यः ग्रन्थः लिख्यते तम् अहं पठामि. लिख्यते इत्यस्य स्थाने लिख्यमाना इति भविष्यति. अतः रामेण यः ग्रन्थः लिख्यमानः अस्ति तम् अहं पठामि. मिलित्वा रामेण लिख्यमानं ग्रन्थम् अहं पठामि. So with these examples, I think it should be pretty clear. We will have some 4 more examples to understand. सीता यत् फलं खादति तस्मिन् बीजाः न सन्ति. इदानीं प्रथमं वाक्यं कर्मणि प्रयोगे कुर्मश्चेत् सीतया यत् फलं खाद्यते तस्मिन् बीजाः न सन्ति. Once you have खाद्यते, you can now convert it to खाद्यमान. So सीतया यत् फलं खाद्यमानम् अस्ति, नपुंसकलिङ्गम् अस्ति अतः खाद्यमानम् अस्ति. तस्मिन् बीजाः न सन्ति. Now you combine the 2 sentences. सीतया खाद्यमाने फले बीजाः न सन्ति. So typically for doing कर्मणि शानच्, don't directly jump to writing a final answer. You might end up in making some mistake here and there. This is an exact step-by-step approach. You can follow that and you will never get a कर्मणि शानच् wrong. वृक्षः वर्धते. Convert it to कर्मणि. वृक्षेण वर्ध्यते. Now you can convert it. वृक्षेण वर्ध्यमानम् अस्ति. अत्र कर्मपदं नास्ति, भावे प्रयोगः अस्ति. अतः सर्वदा प्रथम एकवचने एव रूपं दृश्यते. वृक्षेण नपुंसकलिङ्ग प्रथम एकवचने एव रूपं दृश्यते. वृक्षेण वर्ध्यमानम् अस्ति. So now please understand, if you want to make it as a normal कर्तरि शानच्, it will be वृक्षः वर्धमानः अस्ति. There वर्धमान is a विशेषण of कर्ता. तत्र कर्तृपदस्य विशेषण रूपेण कर्तरि शानच् प्रयोगः कृतः अस्ति. परन्तु अत्र वृक्षेण वर्ध्यमानम् अस्ति इत्यत्र तु कर्मणि शानच् प्रयोगः कृतः अस्ति. कृष्णः यां गीतां भाषते तस्यै नमः. कृष्णाय नमः इति नास्ति, गीतायै नमः इति अस्ति. कृष्णः यां गीतां भाषते तस्यै नमः. कर्मणि प्रयोगे कृष्णेन
या गीता भाष्यते तस्यै नमः, कृष्णेन या गीता भाष्यमाणा अस्ति तस्यै नमः, कृष्णेन भाष्यमाणायै गीतायै नमः। अंतिम उदाहरणं बालिका हसति, सिंपल एक्चुअली, बालिका हसति, बालिकया हस्यते, बालिकया हस्यमानम् अस्ति। सो अगेन अत्र भावे प्रयोग अस्ति, अतः नपुंसकलिंगे प्रथमा एकवचने एव रूपं सिद्ध्यति। बालिका हसति इत्यत्र तु कर्मणि कर्तरि शानच् प्रयोगस्य प्रत्ययस्य प्रयोगः न भवति, कर्तरि शत्रु प्रयोगस्य प्रयोगः भवति। बालिका हसन्ति दीर्घति, बालिका हसन्ति इति तत्र रूपं वाक्यं सिद्ध्यति। कर्मणि प्रयोगे तु शानच् प्रत्ययं प्रयुज्य बालिकया हस्यमानम् अस्ति इति रूपं सिद्ध्यति। So are there any questions about कर्मणि शानच् सन्ति चेत् पृच्छन्तु, नो चेत् अग्रे शानच् इत्यत्रापि भविष्यत् कर्मणि शानच् अपि भवति वा? भविष्यत् कर्मणि अपि शानच् अपि भवति, तत्रापि यक् प्लस् य प्लस् शानच् तदेव भवति। करिष्यते करिष्यमाणः इति वा? करिष्यते करिष्यमाणः तदेव, तत्रापि यक् नास्ति, केवलं स्य प्लस् शानच्। भविष्यत्काले तु यक् कर्मणि मध्ये प्रयोगे न आगच्छति, अतः केवलं स्य प्लस् शानच्। But that is more of a theoretical nature, तस्य उदाहरणानि प्रायः न दृश्यन्ते, अतः अहं तस्य विषये न वदिष्यामि। भवता पूर्वमुक्तं बालिका हसति, बालिका हसन्ति अस्ति इत्यनयोर्मध्ये भेदः, अर्थरूपेण भेदः न विद्यते इति। इदानीम् अत्र बालिका हसति इति अस्ति, यदि बालिका हसन्ति अस्ति इति अस्ति चेदपि तस्य कर्मणि रूपं बालिकया हस्यते इति एव भवति वा? हस्यते एव भवति। If you want to actually be very strict about it, तदा किं वक्तुं शक्नोति? बालिका हसति अस्ति चेत् बालिकया हस्यते, बालिका हसन्ति अस्ति चेत् बालिकया हस्यमानम् अस्ति। So you can convert शत्रु to कर्मणि शानच् and you can convert lat lakar to karmani lat lakar. Parantu tat kevalam theoretical sense only. All these are basically equivalent. So kutrapi kasyapi prayoga kartum shakyate. धन्यवाद। So I think we have covered around 16 pratyayas in this class. So I think that's enough for today. इदानीम् एकम् उदाहरणं पच धातो उदाहरणं स्वीकृत्य सर्वाणि रूपाणि पठामः। We started with will, तत्र वयं किम् उक्तवन्तः? णिच् प्रत्ययान्त रूपं कृत्वा अनन्तरं यति नो चेत् यते इत्यस्य स्थाने क इति स्थापयामः। अतः पच पाचयति चेत् पाचक, पाचकः पचति। तृच् प्रत्ययान्त रूपं कर्तुं तत्र तुमुन् इति रूपं कर्तुं तत्र इत्यस्य स्थाने ऋ इति स्थापयामः। अतः पक्तुं तत्र पक्तृ इति भवति। पक्ता पक्तारौ पक्तारः इति रूपाणि पक्ता पचति। तव्यत् प्रत्ययस्य रूपं मया रोटिका पक्तव्या। सो पक्तव्य इस् द फॉर्म। तत्रापि तुमुन् प्रत्ययान्त रूपं कर्तुं अव्य इति स्थापयामश्चेत् पक्तव्य इति सिद्ध्यति। अनियर् तत्र गुणादेशः भवितुम् अर्हति चेत् करणीयं, नो चेत् तादृशमेव अनीय इति योजनीयम्। अतः अनियर् इत्यत्र पच प्लस अनीय पचनीय, मया अन्नं पचनीयम्। क्त्वा इत्यत्र अव्यय निर्माणं भवति, पच प्लस क्त्वा पक्त्वा। ल्यप् इति केवलम् उपसर्गेण सह एव आगच्छति। अनु प्लस पच इत्यत्र ल्यप् प्रत्ययस्य प्रयोगं कृत्वा अनुपच्च। तुमुन् इत्यत्र पक्तुम्, अहं पक्तुम् इच्छामि, अहं पक्तुम् उपहारगृहं गच्छामि, कुत्रापि पाकशालां गच्छामि। ल्युट् क्रियायाः भावः इत्यस्मिन् अर्थे सः पचति इत्युक्ते सः पचनं करोति। तवतु प्रत्ययः भूतकाले कर्तरि प्रयोगे भवति। त्वं किं पक्ववान्? सो पक्ववान् इस् फॉर त्वं। कर्मणि भावे प्रयोगे तादृश एव क्त प्रत्ययः भवति। त्वया किं पक्वम्? सो सेम सेंटेंस इफ यू पुट इन कर्मणि प्रयोग, त्वया किं पक्वम्। कर्तरिक्त तत्र पच सकर्मक अस्ति, अतः तस्य कर्तरिक्त तु न भवितुमर्हति। तत्र गत्यर्थकः अपि नास्ति, अतः तस्य कर्तरिक्त न भवितुमर्हति। शत्रु प्रत्ययस्य विषये
वर्तमानकालं दर्शयितुं क्रिया कर्तृपदस्य विशेषणं दर्शयितुं पचत् सा पचन्ती अस्ति. So there we saw the rules of prathama, shashtha, dashama gana. There is a numagama. For prathama, chaturtha and dashama gana, there is a numagama. For shashtha gana and for some akaran, for all akaranta dhatus of dvitiya gana, tatra vikalpena nakarasya agama bhavati, अन्येषु स्थलेषु तु न भवति. शानच् पच इति उभयपदी अस्ति, अतः तस्य शत्रुप्रत्ययान्तरूपम् अपि भवति, शानच् प्रत्ययान्तरूपम् अपि भवति. पचमान, सः पचमानः अस्ति. तत्रापि केषुचन स्थलेषु मान इति भवति, केषुचन स्थलेषु आन इति भवति. तस्य नियमाः अस्माभिः दृष्टाः. स्य प्लस् शत्रु भविष्यत्कालार्थं पक्ष्यति, अतः पक्षत्, पक्ष्यन्तं दर्शयामि. Somebody who is going to cook, I am going to see him. स्य प्लस् शानच् भविष्यत्काले कर्मपदस्य विशेषणं दर्शयितुं पक्षमाणं दर्शयामि. So somebody, what is being cooked, कर्तृपदस्य विशेषणं दर्शयितुं, the one who is going to cook, I am going to see him. पक्षमाणं दर्शयामि. यक् प्लस् शानच् वर्तमानकाले एव कर्मणि प्रयोगे कर्मपदस्य विशेषणं दर्शयितुं कर्मणि शानच् प्रत्ययस्य प्रयोगः भवति. रोटिका पच्यमाना अस्ति. So पच्यमाना is a visheshana for rotika. So this is all about the most important 16 pratyaya that you will ever come across. Now I will spend a couple of minutes regarding some more krut pratyayas. ण्यत् पश्यतु, अत्र प्रथम स्तम्भे अस्ति ण्यत्, यत्, घञ्, क्तिन्, णमुल्, अण्, अच्. So you won't see all these as frequently as you see the other ones. परन्तु तत्रापि संक्षेपेण पश्यामः. ण्यत् नो चेत् यत् इत्यत्रापि कर्मणः विशेषणं नो चेत् क्रियायाः भावः इत्यस्मिन् अर्थे प्रत्ययस्य प्रयोगः भवति. यथा ज्ञा, ज्ञेय, तत्र कर्मणः विशेषणम् अस्ति. मया वेदाः ज्ञेयाः. नो चेत् क्रियायाः भावः अस्मिन् अर्थे अहं नाट्यं कृतवान्. तत्र कर्मपदस्य विशेषणमपि भवितुं शक्यते, क्रियायाः भावः अपि भवितुं शक्यते. घञ् इत्यत्र क्रियायाः भावः इति इत्यस्मिन् अर्थे घञ् प्रत्ययः भवति. अहं त्यागं करोमि. त्यज, त्यजनस्य भावः इति त्यागः, द एक्ट् आफ् लिविंग, त्यागः. क्तिन् इति प्रत्ययः क्रियायाः स्त्रीलिङ्गे भावः दर्शयति. यथा स्था धातोः क्तिन् प्रत्यये कृते स्थिति इति सिद्ध्यति. कथमस्ति स्थितिः? सो इट इज अ फेमिनाइन वर्ड. क्रियायाः स्त्रीलिङ्गे भावं कर्तुं क्तिन् प्रत्ययः भवति. णमुल् इति कश्चन प्रत्ययः अस्ति. तस्य अर्थः क्त्वा प्रत्ययस्य एव अर्थः, परन्तु रिपिटिशन्, पौनः पुन्य इत्युक्ते रिपीटेड. सो स्मृ, उदाहरणं पश्यामः चेत् प्रायः स्पष्टं भवेत्. स्मृ प्लस् णमुल्, इट गिव्स स्मारं. स्मारं स्मारं प्रणमति. So again smrutva smrutva pranamati iti artha. So if you are remembering again and then pranamam karoti chet smaram smaram pranamati. यथा क्त्वा प्रत्ययान्त शब्दः अव्ययम् अस्ति, तादृशं णमुल् प्रत्ययान्त शब्दः अपि अव्ययमेव अस्ति. अण् कर्तृर्थे परन्तु कर्मणि उपपदे, इत्युक्ते यत्र कर्म अस्ति, उपपदमस्ति, तत्र एव अस्य अण् प्रत्ययस्य प्रयोगः भवति. यथा कृ इति धातोः अण् प्रत्ययान्तरूपम् अस्ति कार. कुम्भकारं पश्यामि, तत्र कुम्भ इति कर्मपद उपपदमस्ति, कर्मणि उपपदमस्ति. चित्रकारं पश्यामि, कुम्भकारं पश्यामि, शिल्पकारं पश्यामि, एतादृशं रूपाणि सिद्ध्यन्ति. अनन्तरम् अच् इति प्रत्ययः अपि कर्तरार्थे भवति. पच् प्लस् अच्, तत्र पच्, सो फुल् चकार तत्र आगच्छति, तादृशं रूपं भवति. यः पचति सः पचः. So this is a list of some more, probably 8 more, 7 more pratyaya that you might come across at some multiple places in Bhagavad Gita. There are some more, but they are like very rare, so I haven't really added them in this presentation. So there are a couple of comments that I want to make before we stop. Sarvaprathamam tu etesham sarvesham pratyayanam ye mukhyaha arthaha santi tesham vishaye eva adya charcha krita asti. So each pratyaya will have some finer corner cases. For say 10 dhatus, it will have a different meaning or something like that. It will always be there. It's not being taught today. If you want to study this, you can refer any particular book on Krudanta Rupa Nandini, or we can talk about it sometimes later, and then we can
discuss those points. Second is, I have not talked about prakriyayah विषये मया अद्य विशेषरूपेण न उक्तमस्ति. जना इच्छन्ति चेत् एकं प्रत्ययद्वयं वा स्वीकृत्य तस्य प्रक्रियां विशिष्टरूपेण पश्यामः. Third, I have purposely not talked about any sutras today, because when you start talking about Panini sutras, most of the attention goes in interpreting the sutras rather than extracting the gist. So I have tried to stay away from sutras completely, and I have only taught what really matters, the meaning of all these sutras. If you are interested in learning the actual sutras, we can have a separate class regarding that. So this session was primarily meant for giving an overview. Krudanta shabda, krudanta rupanam, krut pratyanam cha, krudanta rupanam cha parichayam datum asya vargadvayasya prayojanam asit. So I hope that is completed. अत्र अभ्यासापि दत्ता अस्ति. निम्नलिखितेषु गीताश्लोकेषु स्थितानां कृदन्तानां परिचयः दीयताम्. So as usual, you don't have to submit this abhyasa to anybody. Just do it for your own sake. Each of these lines will have a lot of krudantas coming in the picture. So krudanta shabdas are extremely common in Sanskrit. So if you take the first line, Drushtva tu pandavanikam vyudham duryodhanastada acharyam sangamya rajavachanam abravit. Drushtva, it starts with a krudanta. Vyudham. दुर्योधनति तत्रापि योधन इति कृदन्त एव अस्ति. आचार्यं तत्र आचार्य अपि कृदन्त एव अस्ति. उपसंगम्य वचनम. So there are a lot of krudantas running everywhere across not just Gita but every book. Whenever you come across any text, try to find out what is a krudanta form and how it can be interpreted and so on. That is the only way with which you can increase your knowledge of Kridanta forms. So I think that's all from my side. If you have any questions, you can ask. Otherwise, I think we will stop here for today. प्रश्नाः सन्ति चेत् वदन्तु, नो चेत् अत्र ध्यानश्लोकम् उक्त्वा समापयामः. प्रश्नः नास्ति इदानीं, किन्तु कृपया अग्रे यथा उक्तं भवता एव एकं सत्रं प्रक्रियां दर्शयितुं कृपया कारयतु. अवश्यं कुर्मः. अनन्तरम् अन्यस्मिन् सत्रे एतादृश किञ्चित् तावद् अधिक उपयोगे नास्ति, उदाहरणम् अधिक उपयोगे नास्ति इति वक्तुं न शक्नुमः. द्वितीय अन्ते यदुक्तं घञ् घञ् प्रत्यय अनन्तरं नमुल् इत्यादीनां विषये तन्मात्रं स्वीकृत्य एकं सत्रमपि चालयतु. तदपि ये प्रत्ययाः सामान्यरूपेण प्रयुक्ताः न सन्ति परन्तु तेषां प्रयोगः दृश्यते, एतादृशाः प्रत्ययाः ये सन्ति तेषां विषये एक सेशन् कर्तुं शक्यते. सो तत्रापि प्रक्रियां त्यक्त्वा कः अर्थः कथं रूपे भवन्ति तदपि वक्तुं शक्नुमः. अन्यदेकं सत्रं तु केवलं प्रक्रिया. परन्तु प्रक्रियायाः विषये किमस्ति, एकं प्रत्ययं स्वीकुर्मश्चेत् क्त इति प्रत्ययं स्वीकुर्मश्चेत् अपि तत्र प्रायः 20 नियमाः सन्ति. अतः दिनद्वयं केवलं एकं प्रत्ययं द्रष्टुम् एव आवश्यकं. परन्तु सूत्रसहितं भवति किल, किं सूत्रसहितं भवान् विवृणोति. सूत्रसहितम् इच्छति चेत् सूत्रसहितं विवृणयिष्यामि, नो चेत् सूत्रं विनापि अर्थम् उक्त्वापि वक्तुं शक्यते. अस्तु अस्तु अस्तु. पश्यामि कथं भवति, कथं कर्तुं शक्यते तत् चिन्तयित्वा अग्रे वदिष्यामि. निश्चयेन. अन्यापि प्रश्नः अस्ति चेत् वदन्तु. So we have talked about lakara तथा गणानां विषये अपि पूर्वं चर्चा कृता अस्ति. इदानीं कृदन्तानां विषये चर्चा कृता अस्ति, अद्यैव अभवत्. If there is any similar topic that you want me to talk, you can tell me. If I think I am qualified about talking it, if I think that I know sufficiently so that I can talk about it, we can arrange some similar sessions and talk about it. अत्र प्रश्नः अग्रे सन्ति चेत् वदन्तु, नो चेत् शान्तिमन्त्रं पठित्वा समापयामः. प्रश्नाः न सन्ति. बहु धन्यवादः. धन्यवादः. अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै पाणिनये नमः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांति. धन्यवाद.
मृदपि च चन्दनम् अस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् मृदपि च चन्दनम् अस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् यत्र च बाला